नारदमुनिकृता एकदन्तस्तुतिः। श्रीगणेशाय नमः। नारद उवाच नमामि गणनाथं च सर्वविघ्नविनाशिनं वेदान्तागोचरं तज्ञैर्गम्यं ब्रह्मैव संस्थितं मनोवाणीविहीनं नो मनोवाणीमयं न च ब्रह्मेशानं कथं स्तौमि सिद्धिबुद्धिपतिं परं तौ दर्शनेन हेरम्ब कृत्कृत्योऽहमं जसा इत्युक्त्वा पूजयामास भक्तिभावसमन्वितः पूजित्वा गणेशानं पुनः तुष्टाव नारदः रोमाञ्चितशरीरोषो भावयुक्तो महामुनिः नमो नमो गणेशाय विघ्नराजाय ते नमः भक्तानां विघ्नहन्त्रे च भक्तानां विघ्नकारिणे अमेयमायया चैव संयुक्ताय नमो नमः योगरूपाय वै तुभ्यं योगिभ्यो मोहदायते विनायकाय सर्वेश नमश्चिन्तामणे नमः अनन्तमहिमाधार नमस्ते चन्द्रमौलये एकदन्ताय देवाय मायेभ्यो मोहदायते नमो नमः परेशाय परात्परतमायते निर्गुणाय नमस्तुभ्यं गुणाकाराय साक्षिणे महाखुवाहनायैव मूषकध्वजधारिणे अनादये नमस्तुभ्यं ज्येष्ठराजाय दुण्डये हत्रे कत्रे सदा पात्रे नानाभेदमयाय च तौ दर्शनसुधापानधृतं मे भ्रान्तिजं महत् मरणं भिन्नभावाख्यं गणेशोऽहं कृस्तव्य न भिन्नं परिपश्यामि तौदते गणनायक शान्तिदं योगमासाद्य प्रसादात्तेन संशयः भक्तिं देहि गणाधीश परां तत्त्वपादपद्मयो कुरु मा गणपत्यं त्वं प्रेमयुक्तं च ते पदि इत्युक्त्वा वीररामाथं त्वं पुनर्गणपो वदत् मदीया भक्तिरत्यन्तं भविष्यति सदाचला इति श्री नारद मुनिकृता एकदन्तस्तुतिः। श्री गणेशार्पणमस्तु। ओम गंगणपते नमः। नारद मुनिकृता एकदन्तस्तुतिः। श्री गणेशाय नमः। नारद उवाच नमामि गणनाथं च सर्वविघ्नविनाशिनं वेदान्तागोचरं तज्ञैर्गम्यं ब्रह्मैव संस्थितं मनोवाणीविहीनं नो मनोवाणीमयं न च ब्रह्मेशानं कथं स्तौमि सिद्धिबुद्धिपतिं परं तौ दर्शनेन हेरम्ब कृत्कृत्योऽहमं जसा इत्युक्त्वा पूजयामास भक्तिभावसमन्वितः पूजित्वा गणेशानं पुनः तुष्टाव नारदः रोमाञ्चितशरीरोषो भावयुक्तो महामुनिः नमो नमो गणेशाय विघ्नराजाय ते नमः भक्तानां विघ्नहन्त्रे च भक्तानां विघ्नकारिणे अमेयमायया चैव संयुक्ताय नमो नमः योगरूपाय वै तुभ्यं योगिभ्यो मोहदायते विनायकाय सर्वेश नमश्चिन्तामणे नमः अनन्तमहिमाधार नमस्ते चन्द्रमौलये एकदन्ताय देवाय मायेभ्यो मोहदायते नमो नमः परेशाय परात्परतमायते निर्गुणाय नमस्तुभ्यं गुणाकाराय साक्षिणे महाखुवाहनायैव मूषकध्वजधारिणे अनादये नमस्तुभ्यं ज्येष्ठराजाय दुण्डये हत्रे कत्रे सदा पात्रे नानाभेदमयाय च तौ दर्शनसुधापानधृतं मे भ्रान्तिजं महत् मरणं भिन्नभावाख्यं गणेशोऽहं कृस्तव्य न भिन्नं परिपश्यामि तौदते गणनायक शान्तिदं योगमासाद्य प्रसादात्तेन संशयः भक्तिं देहि गणाधीश परां तत्त्वपादपद्मयो कुरु मा गणपत्यं त्वं प्रेमयुक्तं च ते पदि इत्युक्त्वा वीररामाथं त्वं पुनर्गणपो वदत् मदीया भक्तिरत्यन्तं भविष्यति सदाचला इति श्री नारद मुनिकृता एकदन्तस्तुतिः। श्री गणेशार्पणमस्तु। ओम गंगणपते नमः। नारद मुनिकृता एकदन्तस्तुतिः। श्री गणेशाय नमः। नारद उवाच नमामि गणनाथं च सर्वविघ्नविनाशिनं वेदान्तागोचरं तज्ञैर्गम्यं ब्रह्मैव संस्थितं
मनोवाणी विहीनं नो मनोवाणीमयं न च ब्रह्मेशानं कथं स्तौमि सिद्धिबुद्धिपतिं परं तौ दर्शनेन हेरम्ब कृत्कृत्योऽहमं जसा इत्युक्त्वा पूजयामास भक्तिभावसमन्वितः पूजित्वा गणेशानं पुनः तुष्टाव नारदः रोमाञ्चितशरीरोषो भावयुक्तो महामुनिः नमो नमो गणेशाय विघ्नराजाय ते नमः भक्तानां विघ्नहन्त्रे च भक्तानां विघ्नकारिणे अमेयमायया चैव संयुक्ताय नमो नमः योगरूपाय वैतुभ्यं योगिभ्यो मोहदायते विनायकाय सर्वेश नमश्चिन्तामणे नमः अनन्तमहिमाधार नमस्ते चन्द्रमौलये एकदन्ताय देवाय मायेभ्यो मोहदायते नमो नमः परेशाय परात्परतमायते निर्गुणाय नमस्तुभ्यं गुणाकाराय साक्षिणे महाखुवाहनायैव मूषकध्वजधारिणे अनादये नमस्तुभ्यं ज्येष्ठराजाय दुण्डये हत्रे कत्रे सदा पात्रे नानाभेदमयाय च तौदर्शनसुधापानधृतं मे भ्रान्तिजं महत् मरणं भिन्नभावाख्यं गणेशोऽहं क्रिस्तव्य न भिन्नं परिपश्यामि तौदते गणनायक शान्तिदं योगमासाद्य प्रसादात्तेन संशयः भक्तिं देहि गणाधीश परां तत्त्वपादपद्मयो कुरु मा गणपत्यं त्वं प्रेमयुक्तं च ते पदी इत्युक्त्वा वीररामाथं त्वं पुनर्गणपो वदत् मदीया भक्तिरत्यन्तं भविष्यति सदाचला इति श्री नारद मुनि कृता एकदन्तस्तुतिः श्री गणेशार्पणमस्तु। ओम गंगणपते नमः। नारद मुनि कृता एकदन्तस्तुतिः श्री गणेशाय नमः। नारद उवाच नमामि गणनाथं च सर्वविघ्नविनाशिनं वेदान्तागोचरं तज्ञैर्गम्यं ब्रह्मैव संस्थितं मनोवाणी विहीनं नो मनोवाणीमयं न च ब्रह्मेशानं कथं स्तौमि सिद्धिबुद्धिपतिं परं तौ दर्शनेन हेरम्ब कृत्कृत्योऽहमं जसा इत्युक्त्वा पूजयामास भक्तिभावसमन्वितः पूजित्वा गणेशानं पुनः तुष्टाव नारदः रोमाञ्चितशरीरोषो भावयुक्तो महामुनिः नमो नमो गणेशाय विघ्नराजाय ते नमः भक्तानां विघ्नहन्त्रे च भक्तानां विघ्नकारिणे अमेयमायया चैव संयुक्ताय नमो नमः योगरूपाय वैतुभ्यं योगिभ्यो मोहदायते विनायकाय सर्वेश नमश्चिन्तामणे नमः अनन्तमहिमाधार नमस्ते चन्द्रमौलये एकदन्ताय देवाय मायेभ्यो मोहदायते नमो नमः परेशाय परात्परतमायते निर्गुणाय नमस्तुभ्यं गुणाकाराय साक्षिणे महाखुवाहनायैव मूषकध्वजधारिणे अनादये नमस्तुभ्यं ज्येष्ठराजाय दुण्डये हत्रे कत्रे सदा पात्रे नानाभेदमयाय च तौदर्शनसुधापानधृतं मे भ्रान्तिजं महत् मरणं भिन्नभावाख्यं गणेशोऽहं क्रिस्तव्य न भिन्नं परिपश्यामि तौदते गणनायक शान्तिदं योगमासाद्य प्रसादात्तेन संशयः भक्तिं देहि गणाधीश परां तत्त्वपादपद्मयो कुरु मा गणपत्यं त्वं प्रेमयुक्तं च ते पदी इत्युक्त्वा वीररामाथं त्वं पुनर्गणपो वदत् मदीया भक्तिरत्यन्तं भविष्यति सदाचला इति श्री नारद मुनि कृता एकदन्तस्तुतिः श्री गणेशार्पणमस्तु। ओम गंगणपते नमः। नारद मुनि कृता एकदन्तस्तुतिः श्री गणेशाय नमः। नारद उवाच नमामि गणनाथं च सर्वविघ्नविनाशिनं वेदान्तागोचरं तज्ञैर्गम्यं ब्रह्मैव संस्थितं मनोवाणी विहीनं नो मनोवाणीमयं न च ब्रह्मेशानं कथं स्तौमि सिद्धिबुद्धिपतिं परं तौ दर्शनेन हेरम्ब कृत्कृत्योऽहमं जसा इत्युक्त्वा पूजयामास भक्तिभावसमन्वितः
पूजित्वा गणेशानं पुनः तुष्टाव नारदः। रोमाञ्चित शरीरोषो भावयुक्तो महामुनिः। नमो नमो गणेशाय विघ्नराजाय ते नमः। भक्तानां विघ्नहन्त्रे च भक्तानां विघ्नकारिणे अमेयमायया चैव संयुक्ताय नमो नमः। योगरूपाय वैतुभ्यं योगिभ्यो मोहदायते विनायकाय सर्वेश नमश्चिन्तामणे नमः। अनन्तमहिमाधार नमस्ते चन्द्रमौलये एकदन्ताय देवाय मायेभ्यो मोहदायते नमो नमः। परेशाय परात्परतमायते निर्गुणाय नमस्तुभ्यं गुणाकाराय साक्षिणे महाखुवाहनायैव मूषकध्वजधारिणे अनादये नमस्तुभ्यं ज्येष्ठराजाय दुण्डये हत्रे कत्रे सदा पात्रे नानाभेदमयाय च तौदर्शनसुधापानधृतं मे भ्रान्तिजं महत् मरणं भिन्नभावाख्यं गणेशोऽहं कृस्तव्य न भिन्नं परिपश्यामि तौदते गणनायक शान्तिदं योगमासाद्य प्रसादात्तेन संशयः भक्तिं देहि गणाधीश परां तत्त्वपादपद्मयो कुरु मा गणपत्यं त्वं प्रेमयुक्तं च ते पदी इत्युक्त्वा वीररामाथं त्वं पुनर्गणपो वदत् मदीया भक्तिरत्यन्तं भविष्यति सदाचला। इति श्री नारद मुनि कृता एकदन्तस्तुतिः। श्री गणेशार्पणमस्तु। ओम गंगणपते नमः। नारद मुनि कृता एकदन्तस्तुतिः। श्री गणेशाय नमः। नारद उवाच नमामि गणनाथं च सर्वविघ्नविनाशिनं वेदान्तागोचरं तज्ञैर्गम्यं ब्रह्मैव संस्थितं मनोवाणी विहीनं नो मनोवाणीमयं न च ब्रह्मेशानं कथं स्तौमि सिद्धिबुद्धिपतिं परं तौ दर्शनेन हेरम्ब कृत्कृत्योऽहमं जसा इत्युक्त्वा पूजयामास भक्तिभावसमन्वितः पूजित्वा गणेशानं पुनः तुष्टाव नारदः। रोमाञ्चित शरीरोषो भावयुक्तो महामुनिः। नमो नमो गणेशाय विघ्नराजाय ते नमः। भक्तानां विघ्नहन्त्रे च भक्तानां विघ्नकारिणे अमेयमायया चैव संयुक्ताय नमो नमः। योगरूपाय वैतुभ्यं योगिभ्यो मोहदायते विनायकाय सर्वेश नमश्चिन्तामणे नमः। अनन्तमहिमाधार नमस्ते चन्द्रमौलये एकदन्ताय देवाय मायेभ्यो मोहदायते नमो नमः। परेशाय परात्परतमायते निर्गुणाय नमस्तुभ्यं गुणाकाराय साक्षिणे महाखुवाहनायैव मूषकध्वजधारिणे अनादये नमस्तुभ्यं ज्येष्ठराजाय दुण्डये हत्रे कत्रे सदा पात्रे नानाभेदमयाय च तौदर्शनसुधापानधृतं मे भ्रान्तिजं महत् मरणं भिन्नभावाख्यं गणेशोऽहं कृस्तव्य न भिन्नं परिपश्यामि तौदते गणनायक शान्तिदं योगमासाद्य प्रसादात्तेन संशयः भक्तिं देहि गणाधीश परां तत्त्वपादपद्मयो कुरु मा गणपत्यं त्वं प्रेमयुक्तं च ते पदी इत्युक्त्वा वीररामाथं त्वं पुनर्गणपो वदत् मदीया भक्तिरत्यन्तं भविष्यति सदाचला। इति श्री नारद मुनि कृता एकदन्तस्तुतिः। श्री गणेशार्पणमस्तु। ओम गंगणपते नमः। नारद मुनि कृता एकदन्तस्तुतिः। श्री गणेशाय नमः। नारद उवाच नमामि गणनाथं च सर्वविघ्नविनाशिनं वेदान्तागोचरं तज्ञैर्गम्यं ब्रह्मैव संस्थितं मनोवाणी विहीनं नो मनोवाणीमयं न च ब्रह्मेशानं कथं स्तौमि सिद्धिबुद्धिपतिं परं तौ दर्शनेन हेरम्ब कृत्कृत्योऽहमं जसा इत्युक्त्वा पूजयामास भक्तिभावसमन्वितः पूजित्वा गणेशानं पुनः तुष्टाव नारदः। रोमाञ्चित शरीरोषो भावयुक्तो महामुनिः। नमो नमो गणेशाय विघ्नराजाय ते नमः। भक्तानां विघ्नहन्त्रे च भक्तानां विघ्नकारिणे
अमेयमायया चैव संयुक्ताय नमो नमः। योगरूपाय वैतुभ्यं योगिभ्यो मोहदायते विनायकाय सर्वेश नमश्चिन्तामणे नमः। अनन्तमहिमाधार नमस्ते चन्द्रमौलये एकदन्ताय देवाय मायेभ्यो मोहदायते नमो नमः। परेशाय परात्परतमायते निर्गुणाय नमस्तुभ्यं गुणाकाराय साक्षिणे महाखुवाहनायैव मूषकध्वजधारिणे अनादये नमस्तुभ्यं ज्येष्ठराजाय दुण्डये हत्रे कत्रे सदा पात्रे नानाभेदमयाय च तौ दर्शनसुधापानधृतं मे भ्रान्तिजं महत् मरणं भिन्नभावाख्यं गणेशोऽहं कृस्तव्य न भिन्नं परिपश्यामि तौदते गणनायक शान्तिदं योगमासाद्य प्रसादात्तेन संशयः भक्तिं देहि गणाधीश परां तत्त्वपादपद्मयो कुरु मा गणपत्यं त्वं प्रेमयुक्तं च ते पदी इत्युक्त्वा वीररामाथं त्वं पुनर्गणपो वदत् मदीया भक्तिरत्यन्तं भविष्यति सदाचला। इति श्री नारद मुनि कृता एकदन्तस्तुतिः। श्री गणेशार्पणमस्तु। ओम गंगणपते नमः। नारद मुनि कृता एकदन्तस्तुतिः। श्री गणेशाय नमः। नारद उवाच नमामि गणनाथं च सर्वविघ्नविनाशिनं वेदान्तागोचरं तज्ञैर्गम्यं ब्रह्मैव संस्थितं मनोवाणी विहीनं नो मनोवाणीमयं न च ब्रह्मेशानं कथं स्तौमि सिद्धिबुद्धिपतिं परं तौ दर्शनेन हेरम्ब कृत्कृत्योऽहमं जसा इत्युक्त्वा पूजयामास भक्तिभावसमन्वितः पूजित्वा गणेशानं पुनः तुष्टाव नारदः रोमाञ्चित शरीरोषो भावयुक्तो महामुनिः नमो नमो गणेशाय विघ्नराजाय ते नमः। भक्तानां विघ्नहन्त्रे च भक्तानां विघ्नकारिणे अमेयमायया चैव संयुक्ताय नमो नमः। योगरूपाय वैतुभ्यं योगिभ्यो मोहदायते विनायकाय सर्वेश नमश्चिन्तामणे नमः। अनन्तमहिमाधार नमस्ते चन्द्रमौलये एकदन्ताय देवाय मायेभ्यो मोहदायते नमो नमः। परेशाय परात्परतमायते निर्गुणाय नमस्तुभ्यं गुणाकाराय साक्षिणे महाखुवाहनायैव मूषकध्वजधारिणे अनादये नमस्तुभ्यं ज्येष्ठराजाय दुण्डये हत्रे कत्रे सदा पात्रे नानाभेदमयाय च तौ दर्शनसुधापानधृतं मे भ्रान्तिजं महत् मरणं भिन्नभावाख्यं गणेशोऽहं कृस्तव्य न भिन्नं परिपश्यामि तौदते गणनायक शान्तिदं योगमासाद्य प्रसादात्तेन संशयः भक्तिं देहि गणाधीश परां तत्त्वपादपद्मयो कुरु मा गणपत्यं त्वं प्रेमयुक्तं च ते पदी इत्युक्त्वा वीररामाथं त्वं पुनर्गणपो वदत् मदीया भक्तिरत्यन्तं भविष्यति सदाचला। इति श्री नारद मुनि कृता एकदन्तस्तुतिः। श्री गणेशार्पणमस्तु। ओम गंगणपते नमः। नारद मुनि कृता एकदन्तस्तुतिः। श्री गणेशाय नमः। नारद उवाच नमामि गणनाथं च सर्वविघ्नविनाशिनं वेदान्तागोचरं तज्ञैर्गम्यं ब्रह्मैव संस्थितं मनोवाणी विहीनं नो मनोवाणीमयं न च ब्रह्मेशानं कथं स्तौमि सिद्धिबुद्धिपतिं परं तौ दर्शनेन हेरम्ब कृत्कृत्योऽहमं जसा इत्युक्त्वा पूजयामास भक्तिभावसमन्वितः पूजित्वा गणेशानं पुनः तुष्टाव नारदः रोमाञ्चित शरीरोषो भावयुक्तो महामुनिः नमो नमो गणेशाय विघ्नराजाय ते नमः। भक्तानां विघ्नहन्त्रे च भक्तानां विघ्नकारिणे अमेयमायया चैव संयुक्ताय नमो नमः।
योगरूपाय वै तुभ्यं योगिभ्यो मोहदायते विनायकाय सर्वेश नमश्चिन्तामणे नमः अनन्तमहिमाधार नमस्ते चन्द्रमौलये एकदन्ताय देवाय मायेभ्यो मोहदायते नमो नमः परेशाय परात्परतमायते निर्गुणाय नमस्तुभ्यं गुणाकाराय साक्षिणे महाखुवाहनायैव मूषकध्वजधारिणे अनादये नमस्तुभ्यं ज्येष्ठराजाय दुण्डये हत्रे कत्रे सदा पात्रे नानाभेदमयाय च तौदर्शनसुधापानधृतं मे भ्रान्तिजं महत् मरणं भिन्नभावाख्यं गणेशोऽहं क्रिस्तव्य न भिन्नं परिपश्यामि तौदते गणनायक शान्तिदं योगमासाद्य प्रसादात्तेन संशयः भक्तिं देहि गणाधीश परां तत्त्वपादपद्मयो कुरु मा गणपत्यं त्वं प्रेमयुक्तं च ते पदी इत्युक्त्वा वीररामाथं त्वं पुनर्गणपो वदत् मदीया भक्तिरत्यन्तं भविष्यति सदाचला इति श्री नारद मुनि कृता एकदन्तस्तुतिः श्री गणेशार्पणमस्तु। ओम गंगणपते नमः। नारद मुनि कृता एकदन्तस्तुतिः श्री गणेशाय नमः। नारद उवाच नमामि गणनाथं च सर्वविघ्नविनाशिनं वेदान्तागोचरं तज्ञैर्गम्यं ब्रह्मैव संस्थितं मनोवाणी विहीनं नो मनोवाणीमयं न च ब्रह्मेशानं कथं स्तौमि सिद्धिबुद्धिपतिं परं तौ दर्शनेन हेरम्ब कृत्कृत्योऽहमं जसा इत्युक्त्वा पूजयामास भक्तिभावसमन्वितः पूजित्वा गणेशानं पुनः तुष्टाव नारदः रोमाञ्चितशरीरोषो भावयुक्तो महामुनिः नमो नमो गणेशाय विघ्नराजाय ते नमः भक्तानां विघ्नहन्त्रे च भक्तानां विघ्नकारिणे अमेयमाय या चैव संयुक्ताय नमो नमः योगरूपाय वै तुभ्यं योगिभ्यो मोहदायते विनायकाय सर्वेश नमश्चिन्तामणे नमः अनन्तमहिमाधार नमस्ते चन्द्रमौलये एकदन्ताय देवाय मायेभ्यो मोहदायते नमो नमः परेशाय परात्परतमायते निर्गुणाय नमस्तुभ्यं गुणाकाराय साक्षिणे महाखुवाहनायैव मूषकध्वजधारिणे अनादये नमस्तुभ्यं ज्येष्ठराजाय दुण्डये हत्रे कत्रे सदा पात्रे नानाभेदमयाय च तौदर्शनसुधापानधृतं मे भ्रान्तिजं महत् मरणं भिन्नभावाख्यं गणेशोऽहं क्रिस्तव्य न भिन्नं परिपश्यामि तौदते गणनायक शान्तिदं योगमासाद्य प्रसादात्तेन संशयः भक्तिं देहि गणाधीश परां तत्त्वपादपद्मयो कुरु मा गणपत्यं त्वं प्रेमयुक्तं च ते पदी इत्युक्त्वा वीररामाथं त्वं पुनर्गणपो वदत् मदीया भक्तिरत्यन्तं भविष्यति सदाचला इति श्री नारद मुनि कृता एकदन्तस्तुतिः श्री गणेशार्पणमस्तु। ओम गंगणपते नमः। नारद मुनि कृता एकदन्तस्तुतिः श्री गणेशाय नमः। नारद उवाच नमामि गणनाथं च सर्वविघ्नविनाशिनं वेदान्तागोचरं तज्ञैर्गम्यं ब्रह्मैव संस्थितं मनोवाणी विहीनं नो मनोवाणीमयं न च ब्रह्मेशानं कथं स्तौमि सिद्धिबुद्धिपतिं परं तौ दर्शनेन हेरम्ब कृत्कृत्योऽहमं जसा इत्युक्त्वा पूजयामास भक्तिभावसमन्वितः पूजित्वा गणेशानं पुनः तुष्टाव नारदः रोमाञ्चितशरीरोषो भावयुक्तो महामुनिः नमो नमो गणेशाय विघ्नराजाय ते नमः भक्तानां विघ्नहन्त्रे च भक्तानां विघ्नकारिणे अमेयमाय या चैव संयुक्ताय नमो नमः
योगरूपाय वैतुभ्यं योगिभ्यो मोहदायते विनायकाय सर्वेश नमश्चिन्तामणे नमः अनन्तमहिमाधार नमस्ते चन्द्रमौलये एकदन्ताय देवाय मायेभ्यो मोहदायते नमो नमः परेशाय परात्परतमायते निर्गुणाय नमस्तुभ्यं गुणाकाराय साक्षिणे महाखुवाहनायैव मूषकध्वजधारिणे अनादये नमस्तुभ्यं ज्येष्ठराजाय दुण्डये हत्रे कत्रे सदा पात्रे नानाभेदमयाय च तौदर्शनसुधापानाधृतं मे भ्रान्तिजं महत् मरणं भिन्नभावाख्यं गणेशोऽहं क्रिस्तव्या न भिन्नं परिपश्यामि तौदते गणनायक शान्तिदं योगमासाद्य प्रसादात्तेन संशयः भक्तिं देहि गणाधीश परां तत्त्वपादपद्मयो कुरु मा गणपत्यं त्वं प्रेमयुक्तं च ते पदी इत्युक्त्वा वीररामाथं त्वं पुनर्गणपो वदत् मदीया भक्तिरत्यन्तं भविष्यति सदाचला इति श्री नारद मुनि कृता एकदन्त स्तुतिः श्री गणेशार्पणमस्तु। ओम गं गणपते नमः।